योगेन चित्तस्य पदेन वाचा मलं शरीरस्य च वैद्यकेन योपाकरोत्तं च प्रवरं मुनिना पतञ्जलि प्राञ्जलिरानतोऽस्मि योगेन चित्तस्य पदेन वाचा मलं शरीरस्य च वैद्यकेन योपाकरोत्तं च प्रवरं मुनिना पतञ्जलि प्राञ्जलिरानतोऽस्मि योगेन चित्तस्य पदेन वाचा मलं शरीरस्य च वैद्यकेन योपाकरोत्तं च प्रवरं मुनीनां पतञ्जलि योगेन चित्तस्य पदेन वाचा मलं शरीरस्य च वैद्यकेन योपाकरोत्तं च प्रवरं मुनिना पतञ्जलि प्राञ्जलिरानतोस्मि योगेन चित्तस्य पदेन वाचा मलं शरीरस्य च वैद्यकेन योपाकरोत्तं च प्रवरं मुनिना पतञ्जलि प्राञ्जलिरानतोस्मि योगेन चित्तस्य पदेन वाचा मलं शरीरस्य च वैद्यकेन योपाकरोत्तं च प्रवरं मुनिना पतञ्जलिप्राञ्जलिरानतोऽस्मि योगेन चित्तस्य पदेन वाचा मलं शरीरस्य च वैद्यकेन योपाकरुतं च प्रवरः स्मि योगेन चित्तस्य पदेन वाचा मलं शरीरस्य च वैद्यकेन योपाकरोत्तं च प्रवरं मुनिना पतञ्जलि प्राञ्जलिरानतोऽस्मि योगेन चित्तस्य पदेन वाचा मलं शरीरस्य च वैद्यकेन योपाकरोत्तं च प्रवरम् पतञ्जलि प्राञ्जलिरानतोस्मि योगेन चित्तस्य पदेन वाचा मलं शरीरस्य च वैद्यकेन योपाकरो च प्रवरं मुनीनां पतञ्जलि प्राञ्जलिरानतोस्मि योगेन चित्तस्य पदेन वाचा मलं शरीरस्य च वैद्यकेन योपाकरोतं च प्रवरं मुनीना पतञ्जलि प्राञ्जलिरानतोऽस्मि